अन्नपतेन्नस्य नो देजनमेवस्य शुकमिनः प्रप्रदातारन्तारिख ऊर्जन्न देहि द्विपदे चतुकपदे चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधायेत्। गायत्रीमन्त्रेण पात्रान् सम्प्रोक्ष। धेनुमुदराम् अमृते कृत्य ग्रासमुद्रयां प्रादर्श सत्यन्तवरतेन परिषिञ्चामि नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। शेषोपचारार्थे प्रार्थनापूर्वक नमस्कारान् करोमि। तथा च मङ्गल आरार्तिक्यदीपं दर्शयामि।